ஸ்ரீமன் நாராயணியம் தசகம் 91 பக்தி மகத்துவம், பக்தியின் பெருமை. ஸ்ரீ ஹரையே நமக. கோபிகா ஜீவனஸ்மரணம். கோவிந்த கோவிந்தா. ஸ்ரீகிருஷ்ணத்வத்பதோபாசனமபயதமம் பத்தமித்யார்த்த திருஷ்டேகே மத்யஸ்யார்த்தஸ்ய மன்யே வியபசரதி பயம் ஏன சர்வாத்மனைவ யத்தாவத்வத் பிரணீதானிக பஜன விதீனாஸ்திதோ மோகமார்கே தாவன்னப்யாவிருதாக்ஷஸ்கலதி ந குஹச்சேத் தேவதேவாகிலாத்மன் भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि। जात्यापीह श्वपाकस्त्वयि निहितमनक कर्म वागिन्द्रियार्थ प्राणो विश्वं पुनीतेन तु विमुखमनास्त्वत्पदात् विप्रवर्यः भीतिर्नाम द्वितीया भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्ति बुद्ध्या निरुन्द्यां माया विद्येतु तस्मिन् पुनरपि न तथा भाति मायादिनाथं तं त्वां भक्त्या महत्या सततमनुभजन्नीश भीतिं विजह्यां भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देव भूयान् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूत पापा श्रेयो मार्गेषु भक्तावधिक बहुमतिर्जन्म कर्माणि भूयो गायन् क्षेमाणि नामानि अपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा उद्यद्दासः कदाचित् कुखचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन्नयि कुरु करुणां लोकबाह्यश्चरेयं भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमते स्त्वन्मयान् यानमानि त्वत्सेवायां हि सिद्ध्येन् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुत्रुडाद्यैर्भवसरणि भवैस्त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्न केन्दोरधिकशिशिरितेन आत्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्यस्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपाद्वित्सु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकमुरुतर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि धृतुमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलि विवशगति दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्मामयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्यवददयि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्वलमुदित विवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरित कथाद्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमयि त्वत्पदे मोदिता हि तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्। श्रीहरये नमः। गोपिका जीवनस्मरणं। गोविन्द गोविन्द।